ओङ्कारपञ्जरशुकीमुपनिषदुद्यानकेलिकलकण्ठीम् आगमविपिनमयूरीम् आर्यामन्तर्विभावये गौरीं दयमानदीर्घनयनां देशकरूपेण दर्शिताभ्युदयां वामकुटनिहितवीणां वरदां सङ्गीतमातृकां वन्दे श्यामतनुसौकुमार्यां सौन्दर्यानन्दसम्पदुन्मेषां तरुणिमकरुणापूरां मदजलकल्लोललोचनां वन्दे नखमुखमुखरितवीणा नादरसास्वादनवनवोल्लासम् मुखमम्बमोदयतु मां मुक्तातटङ्कमुग्धहसितन्ते सरिगमपधनिरतां तां वीणासङ्क्रान्तकान्तहस्तां तां शान्तां मृदुलस्वान्तां कुचभरतां तां नमामि शिवकान्तां अवटुतटघटितचूली ताडिततालीपलाशताटङ्कां वीणावादनवेलाकम्पितशिरसां नमामि मातङ्गीं वीणारवानुषङ्गं विकचमुखाम्बोजमाधुरीभृङ्गीं करुणापूरतरङ्गं कलये मातङ्गकन्यकापाङ्गं मणिभङ्गमे च काङ्गीं मातङ्गीं नौमि सिद्धमातङ्गीं यौवनवनसारङ्गीं सङ्गीताम्भोरुहानुभवभृङ्गीं मेचकमासेचनकं मिथ्यादृष्टान्तमध्यभागं ते मातस्तव स्वरूपं मङ्गलसङ्गीतसौरभं मन्ये।